त्र्यंबकायै च विद्महे अरिष्टस्तम्भनकारिण्ये च धीमहि तन्नो शिवगंगा गौरी प्रचोदयात्। ॐ त्र्यंबकायै च विद्महे अरिष्टस्तम्भनकारिण्ये च धीमहि तन्नो शिवगंगा गौरी प्रचोदयात्। ॐ त्र्यंबकायै च विद्महे अरिष्टस्तम्भनकारिण्ये च धीमहि तन्नो शिवगंगा गौरी प्रचोदयात्। ॐ त्र्यंबकायै च विद्महे अरिष्टस्तम्भनकारिण्ये च धीमहि तन्नो शिवगंगा गौरी प्रचोदयात्। ॐ त्र्यंबकायै च विद्महे अरिष्टस्तम्भनकारिण्ये च धीमहि तन्नो शिवगंगा गौरी प्रचोदयात्।